ॐ श्रीशनैश्चराय नमः। अथ श्रीशनैश्चरसहस्रनामावलिः। ॐ अमिताभाषिणे नमः। ॐ अगहराय नमः। ॐ अशेषदुरितापहाय नमः। ॐ अघोररूपाय नमः। ॐ अतिदीर्घकायाय नमः। ॐ अशेषभयानकाय नमः। ॐ अनन्ताय नमः। ॐ अन्नदात्रे नमः। ॐ अश्वत्थमूलजपप्रियाय नमः। ॐ अतिसम्पत्प्रदाय नमः। ॐ अन्यस्तुत्या प्रकोपिताय नमः। ॐ अपराजिताय नमः। ॐ अद्वितीताय नमः। ॐ अतितेजसे नमः। ॐ अभयप्रदाय नमः। ॐ अष्टमस्थाय नमः। ॐ अञ्जननिभाय नमः। ॐ अखिलात्मने नमः। ॐ अर्कनन्दनाय नमः। ॐ अतिदारुणाय नमः। ॐ अक्षोभ्याय नमः। ॐ अप्सरोभिः प्रपूजिताय नमः। ॐ अभीष्टफलदाय नमः। ॐ अरिष्टमथनाय नमः। ॐ अमरपूजिताय नमः। ॐ अनुग्राह्याय नमः। ॐ अप्रमेयपराक्रमविभीषणाय नमः। ॐ असाध्ययोगाय नमः। ॐ अखिलदोषघ्नाय नमः। ॐ अपराकृताय नमः। ॐ अप्रमेयाय नमः। ॐ अतिसुखदाय नमः। ॐ अमराधिपपूजिताय नमः। ॐ अवलोकात् सर्वनाशाय नमः। ॐ अश्वत्थामद्विरायुधाय नमः। ॐ अपराधसहिष्णवे नमः। ॐ अश्वत्थामसुपूजिताय नमः। ॐ अनन्तपुण्यफलदाय नमः। ॐ अतृप्ताय नमः। ॐ अतिबलाय नमः। ॐ अवलोकात् सर्ववन्द्याय नमः। ॐ अक्षीणकरुणानिधये नमः। ॐ अविद्यामूलनाशाय नमः। ॐ अक्षयफलदायकाय नमः। ॐ आनन्दपरिपूर्णाय नमः। ॐ आयुष्कारकाय नमः। ॐ आश्रितेष्ठार्थवरदाय नमः। ॐ आधिव्याधिहराय नमः। ॐ आनन्दमयाय नमः। ॐ आनन्दकराय नमः। ॐ आयुधधारकाय नमः। ॐ आत्मचक्राधिकारिणे नमः। ॐ आत्मस्तुत्यपरायणाय नमः। ॐ आयुष्कराय नमः। ॐ आनुपूर्व्याय नमः। ॐ आत्मायत्तजगत्त्रयाय नमः। ॐ आत्मनामजपप्रीताय नमः। ॐ आत्माधिकफलप्रदाय नमः। ॐ आदित्यसम्भवाय नमः। ॐ आर्तिभञ्जनाय नमः। ॐ आत्मरक्षकाय नमः। ॐ आपद्वान्धवाय नमः। ॐ आनन्दरूपाय नमः। ॐ आयुःप्रदाय नमः। ॐ आकर्णपूर्णचापाय नमः। ॐ आत्मोदिष्टद्विजप्रदाय नमः। ॐ आनुकूल्याय नमः। ॐ आत्मरूपप्रतिमादानसुप्रियाय नमः। ॐ आत्मारामाय नमः। ॐ आदिदेवाय नमः। ॐ आपन्नार्तिविनाशनाय नमः। ॐ इन्दिरार्चितपादाय नमः। ॐ इन्द्रभोगफलप्रदाय नमः। ॐ इन्द्रदेवस्वरूपाय नमः। ॐ इष्टेष्टवरदायकाय नमः। ॐ इष्टापूर्तिप्रदाय नमः। ॐ इन्दुमतीष्टवरदायकाय नमः। ॐ इन्दिरारमणप्रीताय नमः। ॐ इन्द्रवंशनृपार्चिताय नमः। ॐ इहामुत्रेष्ठफलदाय नमः। ॐ इन्दिरारमणार्चिताय नमः। ॐ ऐद्रियाय नमः। ॐ ईश्वरप्रीताय नमः। ॐ ईषणात्रयवर्जिताय नमः। ॐ उमास्वरूपाय नमः। ॐ उबोध्याय नमः। ॐ उशनाय नमः। ॐ उत्सवप्रियाय नमः। ॐ उमादेव्यर्चनप्रीताय नमः। ॐ उच्चस्थोच्चफलप्रदाय नमः। ॐ उरुप्रकाशाय नमः। ॐ उच्चस्थयोगदाय नमः। ॐ उरुपराक्रमाय नमः। ॐ ऊर्ध्वलोकादिसञ्चारिणे नमः। ॐ ऊर्ध्वलोकादिनायकाय नमः। ॐ ऊर्जस्विने नमः। ॐ ऊनपादाय नमः। ॐ ऋकाराक्षरपूजिताय नमः। ॐ ऋषिप्रोक्तपुराणज्ञाय नमः। ॐ ऋषिभिः परिपूजिताय नमः। ॐ ऋग्वेदवन्द्याय नमः। ॐ ऋग्रूपिणे नमः। ॐ ऋजुमार्गप्रवर्तकाय नमः। ॐ लुलितोद्धारकाय नमः। ॐ लोतभवपाशप्रभञ्जनाय नमः। ॐ लोकाररूपकाय नमः। ॐ लब्धधर्ममार्गप्रवर्तकाय नमः। ॐ एकाधिपत्यसाम्राज्यप्रदाय नमः। ॐ एनोघनाशनाय नमः। ॐ एकपादे नमः। ॐ एकस्मै नमः। ॐ एकोनविंशतिमासभुक्तिदाय नमः। ॐ एकोनविंशतिवर्षदशाय नमः। ॐ एळाङ्कपूजिताय नमः। ॐ ऐश्वर्यफलदाय नमः। ॐ ऐन्द्राय नमः। ॐ ऐरावतसुपूजिताय नमः। ॐ ओंकारजपसुप्रीताय नमः। ॐ ओंकारपरिपूजिताय नमः। ॐ ओंकारबीजाय नमः। ॐ औदार्यहस्ताय नमः। ॐ औन्नत्यदायकाय नमः। ॐ औदार्यगुणाय नमः। ॐ औदार्यशीलाय नमः। ॐ औषधकारकाय नमः। ॐ करपङ्कजसन्नद्धधनुषे नमः। ॐ करुणानिधये नमः। ॐ कालाय नमः। ॐ कठिनचित्ताय नमः। ॐ कालमेघसमप्रभाय नमः। ॐ किरीटिने नमः। ॐ कर्मकृते नमः। ॐ कारयित्रे नमः। ॐ कालसहोदराय नमः। ॐ कालाम्बराय नमः। ॐ काकवाहाय नमः। ॐ कर्मठाय नमः। ॐ काश्यपान्वयाय नमः। ॐ कालचक्रप्रभेदिने नमः। ॐ कालरूपिणे नमः। ॐ कारणाय नमः। ॐ कारिमूर्तये नमः। ॐ कालभर्त्रे नमः। ॐ किरीटमुकुटोज्ज्वलाय नमः। ॐ कार्यकारणकालज्ञाय नमः। ॐ काञ्चनाभरथान्विताय नमः। ॐ कालद्रंष्टाय नमः। ॐ क्रोधरूपाय नमः। ॐ करालिने नमः। ॐ कृष्णकेतनाय नमः। ॐ कालात्मने नमः। ॐ कालकर्त्रे नमः। ॐ कृतान्ताय नमः। ॐ कृष्णगोपप्रियाय नमः। ॐ कालाग्निरुद्ररूपाय नमः। ॐ काश्यपात्मजसम्भवाय नमः। ॐ कृष्णवर्णहयाय नमः। ॐ कृष्णगोक्षीरसुप्रियाय नमः। ॐ कृष्णगोघृतसुप्रीताय नमः। ॐ कृष्णगोदधिषुप्रियाय नमः। ॐ कृष्णगावेकचित्ताय नमः। ॐ कृष्णगोदानुसुप्रियाय नमः। ॐ कृष्णगोदत्तहृदयाय नमः। ॐ कृष्णगोरक्षणप्रियाय नमः। ॐ कृष्णगोग्रासचित्तस्य सर्वपीडानिवारकाय नमः। ॐ कृष्णगोदानशान्तस्य सर्वशान्तिफलप्रदाय नमः। ॐ कृष्णगोस्नानकामस्य गङ्गास्नानफलप्रदाय नमः। ॐ कृष्णगोरक्षणासु सर्वाभीष्टफलप्रदाय नमः। ॐ कृष्णगावप्रियाय नमः। ॐ कपिलापशुषुप्रियाय नमः। ॐ कपिलाक्षीरपानस्य सोमपानफलप्रदाय नमः। ॐ कपिलादानसुप्रीताय नमः। ॐ कपिलाज्यहुतप्रियाय नमः। ॐ कृष्णाय नमः। ॐ कृत्तिकान्तस्थाय नमः। ॐ कृष्णगोवत्ससुप्रियाय नमः। ॐ कृष्णमाल्याम्बरधराय नमः। ॐ कृष्णवर्णतनूरुहाय नमः। ॐ कृष्णकेतवे नमः। ॐ कृशकृष्णदेहाय नमः। ॐ कृष्णाम्बरप्रियाय नमः। ॐ क्रूरचेष्टाय नमः। ॐ क्रूरभावाय नमः। ॐ क्रूरद्रष्टाय नमः। ॐ कुरूपिणे नमः। ॐ कमलापतिसंसेव्याय नमः। ॐ कमलोद्भपूजिताय नमः। ॐ कामितार्थप्रदाय नमः। ॐ कामधेनुपूजनसुप्रियाय नमः। ॐ कामधेनुसमाराध्याय नमः। ॐ कृपायुषविवर्धनाय नमः। ॐ कामधेन्वेकचित्ताय नमः। ॐ कृपराजसुपूजिताय नमः। ॐ कामदोग्ध्रे नमः। ॐ क्रुद्धाय नमः। ॐ कुरुवंशसुपूजिताय नमः। ॐ कृष्णाङ्गमहीसीद्रोग्ध्रे नमः। ॐ कृष्णेन कृतपूजनाय नमः। ॐ कृष्णाङ्गमहिषीदानप्रियाय नमः। ॐ कोणस्थाय नमः। ॐ कृष्णाङ्गमहिषीदानलोलूपाय नमः। ॐ कामपूजिताय नमः। ॐ क्रूरावलोकनात् सर्वनाशाय नमः। ॐ कृष्णाङ्गदप्रियाय नमः। ॐ खद्योताय नमः। ॐ खण्डनाय नमः। ॐ खड्गधराय नमः। ॐ खेचरपूजिताय नमः। ॐ खरांशुतनयाय नमः। ॐ खगानां पतिवाहनाय नमः। ॐ गोसवासक्तहृदयाय नमः। ॐ गोचरस्थानदोषहृदय नमः। ॐ गृहराध्याधिपाय नमः। ॐ गृहराजमहाबलाय नमः। ॐ गृध्रवाहाय नमः। ॐ गृहपतये नमः। ॐ गोचराय नमः। ॐ गानलोलुपाय नमः। ॐ घोराय नमः। ॐ घर्माय नमः। ॐ घनतमसे नमः। ॐ घर्मिणे नमः। ॐ घनकृपान्विताय नमः। ॐ घननीलाम्बरधराय नमः। ॐ डाडिवर्णसुसङ्गिताय नमः। ॐ चक्रवर्तिसमाराध्याय नमः। ॐ चन्द्रमत्यसमर्चिताय नमः। ॐ चन्द्रमर्त्यार्तिहारिणे नमः। ॐ चराचरसुखप्रदाय नमः। ॐ चतुर्भुजाय नमः। ॐ चापहस्ताय नमः। ॐ चराचरहितप्रदाय नमः। ॐ छायापुत्राय नमः। ॐ छत्रधराय नमः। ॐ छायादेवीसुताय नमः। ॐ जयप्रदाय नमः। ॐ जगन्नीलाय नमः। ॐ जपतां सर्वसिद्धिदाय नमः। ॐ जपविध्वस्तविमुखाय नमः। ॐ जम्भारिपरिपूजिताय नमः। ॐ जम्भारिवन्द्याय नमः। ॐ जयदाय नमः। ॐ जगज्जनमनोहराय नमः। ॐ जगत्त्रयप्रकुपिताय नमः। ॐ जगत्राणपरायणाय नमः। ॐ जयाय नमः। ॐ जयप्रदाय नमः। ॐ जगदानन्दकारकाय नमः। ॐ ज्योतिषे नमः। ॐ ज्योतिषां श्रेष्ठाय नमः। ॐ ज्योतिःशास्त्रप्रवर्तकाय नमः। ॐ झर्झरीकृतदेहाय नमः। ॐ झल्लरीवाद्यसुप्रियाय नमः। ॐ ज्ञानमूर्तये नमः। ॐ ज्ञानगम्याय नमः। ॐ ज्ञानिने नमः। ॐ ज्ञानमहानिधये नमः। ॐ ज्ञानप्रबोधकाय नमः। ॐ ज्ञानदृष्ट्यावलोकिताय नमः। ॐ टङ्किताखिललोकाय नमः। ॐ टङ्किते नस्तमोरवये नमः। ॐ टङ्कारकारकाय नमः। ॐ टङ्कृताय नमः। ॐ टाम्भदप्रियाय नमः। ॐ ठकारमयसर्वस्वाय नमः। ॐ ठकारकृतपूजिताय नमः। ॐ ढक्कावाद्यप्रीतिकराय नमः। ॐ डमड्डमरुकप्रियाय नमः। ॐ डम्बरप्रभवाय नमः। ॐ डम्भाय नमः। ॐ ढक्कानादप्रियङ्कराय नमः। ॐ डाकिनी शाकिनी भूतसर्वोपद्रवकारकाय नमः। ॐ डाकिनी शाकिनी भूतसर्वोपद्रवनाशकाय नमः। ॐ ढकाररूपाय नमः। ॐ ढाम्भिकाय नमः। ॐ ळकारजपशुप्रियाय नमः। ॐ ळकारमयमन्त्रार्थाय नमः। ॐ ळकारेकशिरोमणये नमः। ॐ ळकारवचनानन्दाय नमः। ॐ ळकारकरुणामयाय नमः। ॐ ळकारमयसर्वस्वाय नमः। ॐ ळकारेकपरायणाय नमः। ॐ तर्जनीधृतमुद्राय नमः। ॐ तपसां फलदायकाय नमः। ॐ त्रिविक्रमनुताय नमः। ॐ त्रयीमयवपुर्धराय नमः। ॐ तपस्विने नमः। ॐ तपसा दग्धदेहाय नमः। ॐ ताम्राधराय नमः। ॐ त्रिकालवेदितव्याय नमः। ॐ त्रिकालमतितोषिताय नमः। ॐ तुलोच्चयाय नमः। ॐ त्रासकराय नमः। ॐ तिलतेलप्रियाय नमः। ॐ तिलान्नसन्तुष्टमनसे नमः। ॐ तिलदानप्रियाय नमः। ॐ तिलभक्ष्यप्रियाय नमः। ॐ तिलचूर्णप्रियाय नमः। ॐ तिलखण्डप्रियाय नमः। ॐ तिलापूपप्रियाय नमः। ॐ तिलहोमप्रियाय नमः। ॐ तापत्रयनिवारकाय नमः। ॐ तिलतर्पणसन्तुष्टाय नमः। ॐ तिलतेलान्नतोषिताय नमः। ॐ तिलेकदत्तहृदयाय नमः। ॐ तेजस्विने नमः। ॐ तेजसानिधये नमः। ॐ तेजसादित्यसङ्काशाय नमः। ॐ तेजोमयवपुर्धराय नमः। ॐ तत्त्वज्ञाय नमः। ॐ तत्त्वगाय नमः। ॐ तीव्राय नमः। ॐ तपोरूपाय नमः। ॐ तपोमयाय नमः। ॐ तुष्टिदाय नमः। ॐ तुष्टिकृते नमः। ॐ तीक्ष्णाय नमः। ॐ त्रिमूर्तये नमः। ॐ त्रिगुणात्मकाय नमः। ॐ तिलदीपप्रियाय नमः। ॐ तस्य पीडानिवारकाय नमः। ॐ तिलोत्तमामेनकादिनर्तनप्रियाय नमः। ॐ त्रिभागमष्टवर्गाय नमः। ॐ स्थूलरोम्णे नमः। ॐ स्थिराय नमः। ॐ स्थिताय नमः। ॐ स्थायिने नमः। ॐ स्थापकाय नमः। ॐ स्थूलसूक्ष्मप्रदर्शकाय नमः। ॐ दशरथार्चितपादाय नमः। ॐ दशरथस्तोत्रतोषिताय नमः। ॐ दशरथप्रार्थनालिप्तदुर्भिक्षविनिवारकाय नमः। ॐ दशरथप्रार्थनालिप्तवरद्वयप्रदायकाय नमः। ॐ दशरथस्वात्मदर्शिने नमः। ॐ दशरथाभीष्टदायकाय नमः। ॐ दोर्भिर्धनुर्धराय नमः। ॐ दीर्घश्रमसृजटाधराय नमः। ॐ दशरथस्तोत्रवरदाय नमः। ॐ दशरथाभीप्सितप्रदाय नमः। ॐ दशरथस्तोत्रसन्तुष्टाय नमः। ॐ दशरथेन सुपूजिताय नमः। ॐ द्वादशाष्टमजन्मस्थाय नमः। ॐ देवपुङ्गवपूजिताय नमः। ॐ देवदानवदर्पघ्नाय नमः। ॐ दिनं प्रतिमुनस्तुताय नमः। ॐ द्वादशस्थाय नमः। ॐ द्वादशात्मश्रुताय नमः। ॐ द्वादशनामभृते नमः। ॐ द्युतिस्थाय नमः। ॐ द्वादशार्कसूनवे नमः। ॐ देवज्ञपूजिताय नमः। ॐ देवज्ञचित्तवासिने नमः। ॐ दमयन्त्यासुपूजिताय नमः। ॐ द्वादशब्दां तु दुर्भिक्षकारिणे नमः। ॐ दुःस्वप्ननाशनाय नमः। ॐ दुराराध्याय नमः। ॐ दुराधर्षाय नमः। ॐ दमयन्ते वरप्रदाय नमः। ॐ दुष्टदूराय नमः। ॐ दुराचारशमनाय नमः। ॐ दोषवर्जिताय नमः। ॐ दुस्सहाय नमः। ॐ दोषहन्त्रे नमः। ॐ दुर्लभाय नमः। ॐ दुर्गमाय नमः। ॐ दुःखप्रदाय नमः। ॐ दुःखहन्त्रे नमः। ॐ दीप्तरञ्जितदिङ्मुखाय नमः। ॐ दीप्यमानमुखाम्भोजाय नमः। ॐ दमयन्त्या शिवप्रदाय नमः। ॐ दुर्निरीक्षाय नमः। ॐ दृष्टमात्रदैत्यमण्डलनाशकाय नमः। ॐ द्विजदानेकनिरतराय नमः। ॐ द्विजाराधनतत्पराय नमः। ॐ द्विजसर्वार्तिहारिणे नमः। ॐ द्विजराजसमर्चिताय नमः। ॐ द्विजदानेकचित्ताय नमः। ॐ द्विजराजप्रियङ्कराय नमः। ॐ द्विजाय नमः। ॐ द्विजप्रियाय नमः। ॐ द्विजराजेष्टदायकाय नमः। ॐ द्विजरूपाय नमः। ॐ द्विजश्रेष्ठाय नमः। ॐ दोषदाय नमः। ॐ दुस्सहाय नमः। ॐ देवादिदेवाय नमः। ॐ देवेशाय नमः। ॐ देवराजसुपूजिताय नमः। ॐ देवराजेष्टवरदाय नमः। ॐ देवराजप्रियङ्कराय नमः। ॐ देवादिवन्दिताय नमः। ॐ दिव्यतनवे नमः। ॐ देवशिखामणये नमः। ॐ देवगानप्रियाय नमः। ॐ देवदेशिकपुङ्गवाय नमः। ॐ द्विजात्मजासमाराध्याय नमः। ॐ ध्येयाय नमः। ॐ धर्मिणे नमः। ॐ धनुर्धराय नमः। ॐ धनुष्मते नमः। ॐ धनदात्रे नमः। ॐ धर्माधर्मविवर्जिताय नमः। ॐ धर्मरूपाय नमः। ॐ धनुर्दिव्याय नमः। ॐ धर्मशास्त्रात्मचेतनाय नमः। ॐ धर्मराजप्रियकराय नमः। ॐ धर्मराजसुपूजिताय नमः। ॐ धर्मराजेष्टवरदाय नमः। ॐ धर्माभीष्टफलप्रदाय नमः। ॐ नित्यतृप्तस्वभावाय नमः। ॐ नित्यकर्मरताय नमः। ॐ निजपीडार्तिहारिणे नमः। ॐ निजभक्तेष्टदायकाय नमः। ॐ निर्मासदेहाय नमः। ॐ नीलाय नमः। ॐ निजस्तोत्रबहुप्रियाय नमः। ॐ नलस्तोत्रप्रियाय नमः। ॐ नलराजसुपूजिताय नमः। ॐ नक्षत्रमण्डलगताय नमः। ॐ नमतां प्रियकारकाय नमः। ॐ नित्यार्चितपदाम्भोजाय नमः। ॐ निजाज्ञापरिपालकाय नमः। ॐ नवग्रहवराय नमः। ॐ नीलवपुषे नमः। ॐ नलकरार्चिताय नमः। ॐ नलप्रियानन्दिताय नमः। ॐ नलक्षेत्रनिवासकाय नमः। ॐ नलपाकप्रियाय नमः। ॐ नलपद्वञ्जनक्षमाय नमः। ॐ नलसर्वार्तिहारिणे नमः। ॐ नलेनात्मार्थपूजिताय नमः। ॐ निपाटवीनिवासाय नमः। ॐ नलाभीष्टवरप्रदाय नमः। ॐ नलतीर्थसुकृतस्नानसर्वपीडानिवारकाय नमः। ॐ नलेशदर्शनस्यासु साम्राज्यपदवीप्रदाय नमः। ॐ नक्षत्ररास्यधिपाय नमः। ॐ नीलध्वजविराजिताय नमः। ॐ नित्ययोगरताय नमः। ॐ नवरत्नविभूषिताय नमः। ॐ नवधाभज्यदेहाय नमः। ॐ नवीकृतजगत्त्रयाय नमः। ॐ नवग्रहाधिपाय नमः। ॐ नवाक्षरजप्रियाय नमः। ॐ नवात्मने नमः। ॐ नवचक्रात्मने नमः। ॐ नवतत्त्वाधिपाय नमः। ॐ नवोदनप्रियाय नमः। ॐ नवधान्यप्रियाय नमः। ॐ निष्कण्टकाय नमः। ॐ निःस्पृहाय नमः। ॐ निरपेक्षाय नमः। ॐ निरामयाय नमः। ॐ नागराजार्चितपदाय नमः। ॐ नागराजप्रियङ्कराय नमः। ॐ नागराजेष्ठवरदाय नमः। ॐ नागाभरणभूषिताय नमः। ॐ नागेन्द्रगाननिरताय नमः। ॐ नानाभरणभूषिताय नमः। ॐ नवमित्रस्वरूपाय नमः। ॐ नानाश्चर्यविधायकाय नमः। ॐ नानाद्वीपाधिकर्त्रे नमः। ॐ नानालिपिसमावृताय नमः। ॐ नानारूपजगत्स्रष्टे नमः। ॐ नानारूपजनाश्रयाय नमः। ॐ नानालोकाधिपाय नमः। ॐ नानाभाषाप्रियाय नमः। ॐ नानारूपाधिकारिणे नमः। ॐ नवरत्नप्रियाय नमः। ॐ नानाविचित्रवेषाढ्याय नमः। ॐ नानाचित्रविधायकाय नमः। ॐ नीलजीमुतसङ्काशाय नमः। ॐ नीलमेघसमप्रभाय नमः। ॐ नीलाञ्जनचयप्रख्याय नमः। ॐ नीलवस्त्रधरप्रियाय नमः। ॐ नीचभाषाप्रचारज्ञाय नमः। ॐ नीचे स्वल्पफलप्रदाय नमः। ॐ नानागमविधानज्ञाय नमः। ॐ नानानृपसमावृताय नमः। ॐ नानावर्णाकृतये नमः। ॐ नानावर्णस्वरार्तवाय नमः। ॐ नागलोकान्तवासिने नमः। ॐ नक्षत्रयसंयुताय नमः। ॐ नभादिलोकसम्भूताय नमः। ॐ नामस्तोत्रबहुप्रियाय नमः। ॐ नामपारायणप्रीताय नमः। ॐ नामार्चनवरप्रदाय नमः। ॐ नामस्तोत्रेकचित्ताय नमः। ॐ नानारोगार्तिभञ्जनाय नमः। ॐ नवग्रहसमाराध्याय नमः। ॐ नवग्रहभयापहाय नमः। ॐ नवग्रहसुसम्पूज्याय नमः। ॐ नानावेदसुरक्षकाय नमः। ॐ नवग्रहाधिराजाय नमः। ॐ नवग्रहजपप्रियाय नमः। ॐ नवग्रहमयञ्ज्योतिषे नमः। ॐ नवग्रहवरप्रदाय नमः। ॐ नवग्रहाणामधिपाय नमः। ॐ नवग्रहसुपीडिताय नमः। ॐ नवग्रहाधीश्वराय नमः। ॐ नवमाणिक्यशोभिताय नमः। ॐ परमात्मने नमः। ॐ परब्रह्मणे नमः। ॐ परमेश्वर्यकारणाय नमः। ॐ प्रपन्नभयहारिणे नमः। ॐ प्रमत्तासुरशिक्षकाय नमः। ॐ प्रासहस्ताय नमः। ॐ पङ्गुपादाय नमः। ॐ प्रकाशात्मने नमः। ॐ प्रतापवते नमः। ॐ पावनाय नमः। ॐ परिशुद्धात्मने नमः। ॐ पुत्रपौत्रप्रवर्धनाय नमः। ॐ प्रसन्नात् सर्वसुखदाय नमः। ॐ प्रसन्नेक्षणाय नमः। ॐ प्रजापत्याय नमः। ॐ प्रियकराय नमः। ॐ प्रणतेप्सितराज्यदाय नमः। ॐ प्रजानां जीवहेतवे नमः। ॐ प्राणिनां परिपालकाय नमः। ॐ प्राणरूपिणे नमः। ॐ प्राणधारिणे नमः। ॐ प्रज्ञानां हितकारकाय नमः। ॐ प्राज्ञाय नमः। ॐ प्रशान्ताय नमः। ॐ प्रज्ञावते नमः। ॐ प्रजारक्षणदीक्षिताय नमः। ॐ प्रावृष्ण्येयाय नमः। ॐ प्राणकारिणे नमः। ॐ प्रसन्नोत्सववन्दिताय नमः। ॐ प्रज्ञानिवासहेतवे नमः। ॐ पुरुषार्थेकसाधनाय नमः। ॐ प्रज्ञाकराय नमः। ॐ प्रातिकूल्याय नमः। ॐ पिङ्गलाक्षाय नमः। ॐ प्रसन्नधिये नमः। ॐ प्रपञ्चात्मने नमः। ॐ प्रसवित्रे नमः। ॐ पुराणपुरुषोत्तमाय नमः। ॐ पुराणपुरुषाय नमः। ॐ पुरुहूताय नमः। ॐ प्रपञ्चधृते नमः। ॐ प्रतिष्ठिताय नमः। ॐ प्रीतिकराय नमः। ॐ प्रियकारिणे नमः। ॐ प्रयोजनाय नमः। ॐ प्रीतिमते नमः। ॐ प्रवरस्तुत्याय नमः। ॐ पुरूरवसमार्चिताय नमः। ॐ प्रपञ्चकारिणे नमः। ॐ पुण्याय नमः। ॐ पुरुहूतसमर्चिताय नमः। ॐ पाण्डवादिषु संसेव्याय नमः। ॐ प्रणवाय नमः। ॐ पुरुषार्थदाय नमः। ॐ पयोदसमवर्णाय नमः। ॐ पाण्डुपुत्रार्तिभञ्जनाय नमः। ॐ पाण्डुपुत्रेष्टदात्रे नमः। ॐ पाण्डवानां हितङ्कराय नमः। ॐ पञ्चपाण्डवपुत्राणां सर्वाभीष्टफलप्रदाय नमः। ॐ पञ्चपाण्डवपुत्राणां सर्वारिष्टनिवारकाय नमः। ॐ पाण्डुपुत्राद्यर्चिताय नमः। ॐ पूर्वजाय नमः। ॐ प्रपञ्चभृते नमः। ॐ परचक्रप्रभेदिने नमः। ॐ पाण्डवेषु वरप्रदाय नमः। ॐ परब्रह्मस्वरूपाय नमः। ॐ पराज्ञापरिवर्जिताय नमः। ॐ परात्पराय नमः। ॐ पाशहन्त्रे नमः। ॐ परमाणवे नमः। ॐ प्रपञ्चकृते नमः। ॐ पातङ्गिने नमः। ॐ पुरुषाकाराय नमः। ॐ परशम्भुसमुद्भवाय नमः। ॐ प्रसन्नात् सर्वसुखदाय नमः। ॐ प्रपञ्चोद्भवसम्भवाय नमः। ॐ प्रसन्नाय नमः। ॐ परमोदाराय नमः। ॐ पराहङ्कारभञ्जनाय नमः। ॐ पराय नमः। ॐ परमकारुण्याय नमः। ॐ परब्रह्ममयाय नमः। ॐ प्रपन्नभयहारिणे नमः। ॐ प्रणतार्तिहराय नमः। ॐ प्रसादकृते नमः। ॐ प्रपञ्चाय नमः। ॐ पराशक्तिसमुद्भवाय नमः। ॐ प्रदानपावनाय नमः। ॐ प्रशान्तात्मने नमः। ॐ प्रभाकराय नमः। ॐ प्रपञ्चात्मने नमः। ॐ प्रपञ्चोमशमनाय नमः। ॐ पृथिवीपतये नमः। ॐ परशुरामसमाराध्याय नमः। ॐ परशुरामवरप्रदाय नमः। ॐ परशुरामचिरञ्जीविप्रदाय नमः। ॐ परमपावनाय नमः। ॐ परमहंसस्वरूपाय नमः। ॐ परमहंससुपूजिताय नमः। ॐ पञ्चनक्षत्राधिपाय नमः। ॐ पञ्चनक्षत्रसेविताय नमः। ॐ प्रपञ्चरक्षित्रे नमः। ॐ प्रपञ्चस्य भयङ्कराय नमः। ॐ फलदानप्रियाय नमः। ॐ फलहस्ताय नमः। ॐ फलप्रदाय नमः। ॐ फलाभिषेकप्रियाय नमः। ॐ फल्गुनस्य वरप्रदाय नमः। ॐ फल्गुनस्य वरप्रदाय नमः। ॐ फुटर्च्छमितपापोघाय नमः। ॐ फल्गुनेन प्रपूजिताय नमः। ॐ फणिराजप्रियाय नमः। ॐ फुल्लाम्बुजविलोचनाय नमः। ॐ बलिप्रियाय नमः। ॐ बलिने नमः। ॐ बभ्रुवे नमः। ॐ ब्रह्मविष्ण्वीशक्लेशकृते नमः। ॐ ब्रह्मविष्ण्वीशरूपाय नमः। ॐ ब्रह्मसक्रादिदुर्लभाय नमः। ॐ वासदृष्ट्या प्रमेयाङ्गाय नमः। ॐ बिभ्रत्कवचकुण्डलाय नमः। ॐ बहुश्रुताय नमः। ॐ बहुमतये नमः। ॐ ब्रह्मण्याय नमः। ॐ ब्राह्मणप्रियाय नमः। ॐ बलप्रमथनाय नमः। ॐ ब्रह्मणे नमः। ॐ बहुरूपाय नमः। ॐ बहुप्रदाय नमः। ॐ बालार्कद्युतिमतये नमः। ॐ बालाय नमः। ॐ बृहद्वक्षसे नमः। ॐ बृहत्तनवे नमः। ॐ ब्रह्माण्डभेदकृते नमः। ॐ भक्तसर्वार्थसाधकाय नमः। ॐ भव्याय नमः। ॐ भोक्त्रे नमः। ॐ भीतिकृते नमः। ॐ भक्तानुग्रहकारकाय नमः। ॐ भीषणाय नमः। ॐ भेक्षकारिणे नमः। ॐ भूसुरादिसुपूजिताय नमः। ॐ भोगभाग्यप्रदाय नमः। ॐ भस्मीकृतजगत्त्रयाय नमः। ॐ भयानकाय नमः। ॐ भानुशूनवे नमः। ॐ भूतिभूषितविग्रहाय नमः। ॐ भास्वद्रताय नमः। ॐ भक्तिमतां सुलभाय नमः। ॐ भ्रुकुटीमुखाय नमः। ॐ भवभूतगणेस्तुत्याय नमः। ॐ भूतसङ्गसमावृताय नमः। ॐ भ्राजिष्णवे नमः। ॐ भगवते नमः। ॐ भीमाय नमः। ॐ भक्ताभीष्टवरप्रदाय नमः। ॐ भवभक्तेकचित्ताय नमः। ॐ भक्तिगीतस्ववोन्मुखाय नमः। ॐ भूतसन्तोषकारिणे नमः। ॐ भक्तानां चित्तशोधनाय नमः। ॐ भक्तिगम्याय नमः। ॐ भयहराय नमः। ॐ भावज्ञाय नमः। ॐ भक्तसुप्रियाय नमः। ॐ भूतिदाय नमः। ॐ भूतिकृते नमः। ॐ भोज्याय नमः। ॐ भूतात्मने नमः। ॐ भुवनेश्वराय नमः। ॐ मन्दाय नमः। ॐ मन्दगतये नमः। ॐ मासमेव प्रपूजिताय नमः। ॐ मुचुकुन्दसमाराध्याय नमः। ॐ मुचुकुन्दवरप्रदाय नमः। ॐ मुचुकुन्दार्चितपदाय नमः। ॐ महारूपाय नमः। ॐ महायशसे नमः। ॐ महाभोगिने नमः। ॐ महायोगिने नमः। ॐ महाकायाय नमः। ॐ महाप्रभवे नमः। ॐ महेशाय नमः। ॐ महदेश्वर्याय नमः। ॐ मन्दारकुसुमप्रियाय नमः। ॐ महाक्रतवे नमः। ॐ महामानिने नमः। ॐ महाधीराय नमः। ॐ महाजयाय नमः। ॐ महावीराय नमः। ॐ महाशान्ताय नमः। ॐ मण्डलस्थाय नमः। ॐ महादुतये नमः। ॐ महासुताय नमः। ॐ महोदाराय नमः। ॐ महनीयाय नमः। ॐ महोदयाय नमः। ॐ मैथिलीवरदायिने नमः। ॐ मार्ताण्डस्य द्वितीयजाय नमः। ॐ मैथिलीप्रार्थनाक्लिप्तदशकण्ठशिरोपहृते नमः। ॐ मरामरहराराध्याय नमः। ॐ महेन्द्रादिसुरार्चिताय नमः। ॐ महारथाय नमः। ॐ महावेगाय नमः। ॐ मणिरत्नविभूषिताय नमः। ॐ मेषनीचाय नमः। ॐ महाघोराय नमः। ॐ महासौरये नमः। ॐ मनुप्रियाय नमः। ॐ महादीर्घाय नमः। ॐ महाग्रासाय नमः। ॐ महदैश्वर्यदायकाय नमः। ॐ महाशुष्काय नमः। ॐ महारौद्राय नमः। ॐ मुक्तिमार्गप्रदर्शकाय नमः। ॐ मकरकुम्भाधिपाय नमः। ॐ मृकण्डुतनयार्चिताय नमः। ॐ मन्त्राधिष्ठानरूपाय नमः। ॐ मल्लिकाकुसुमप्रियाय नमः। ॐ महामन्त्रस्वरूपाय नमः। ॐ महायन्त्रस्थिताय नमः। ॐ महाप्रकाशदिव्यात्मने नमः। ॐ महादेवप्रियाय नमः। ॐ महाबलिसमाराध्याय नमः। ॐ महर्षिगणपूजिताय नमः। ॐ मन्दचारिणे नमः। ॐ महामायिने नमः। ॐ माषदानप्रियाय नमः। ॐ माशोदनप्रीतचित्ताय नमः। ॐ महाशक्तये नमः। ॐ महागुणाय नमः। ॐ यशस्कराय नमः। ॐ योगदात्रे नमः। ॐ यज्ञाङ्गाय नमः। ॐ युगन्धराय नमः। ॐ योगिने नमः। ॐ योग्याय नमः। ॐ याम्याय नमः। ॐ योगरूपिणे नमः। ॐ युगाधिपाय नमः। ॐ यज्ञभृते नमः। ॐ यजमानाय नमः। ॐ योगाय नमः। ॐ योगविदाम्बराय नमः। ॐ यक्षराक्षसवेतालाकूष्माण्डादिप्रपूजिताय नमः। ॐ यमप्रत्यधिदेवाय नमः। ॐ युगपद्भोगदायकाय नमः। ॐ योगप्रियाय नमः। ॐ योगयुक्ताय नमः। ॐ यज्ञरूपाय नमः। ॐ युगान्तकृते नमः। ॐ रघुवंशसमाराध्याय नमः। ॐ रौद्राय नमः। ॐ रौद्राकृतये नमः। ॐ रघुनन्दनसल्लापाय नमः। ॐ रघुप्रोक्तजपप्रियाय नमः। ॐ रौद्ररूपिणे नमः। ॐ रथारूढाय नमः। ॐ राघवेष्टवरप्रदाय नमः। ॐ रथिने नमः। ॐ रौद्राधिकारिणे नमः। ॐ राघवेण समर्चिताय नमः। ॐ रोषात् सर्वस्य हारिणे नमः। ॐ राघवेण सुपूजिताय नमः। ॐ राशिद्वयाधिपाय नमः। ॐ रघुभिः परिपूजिताय नमः। ॐ राज्यभूपाकराय नमः। ॐ राजराजेन्द्रवन्दिताय नमः। ॐ रत्नकेयूरभूषाढ्याय नमः। ॐ रमानन्दनवन्दिताय नमः। ॐ रघुपौरुषसन्तुष्टाय नमः। ॐ रघुस्तोत्रबहुप्रियाय नमः। ॐ रघुवंशनृपेः पूज्याय नमः। ॐ रणन्मञ्जीरनूपुराय नमः। ॐ रविनन्दनाय नमः। ॐ राजेन्द्राय नमः। ॐ रघुवंशप्रियाय नमः। ॐ लोहजप्रतिमादानप्रियाय नमः। ॐ लावण्यविग्रहाय नमः। ॐ लोकचूडामणये नमः। ॐ लक्ष्मीवाणीस्तुतिप्रियाय नमः। ॐ लोकरक्षाय नमः। ॐ लोकशिक्षाय नमः। ॐ लोकलोचनरञ्जिताय नमः। ॐ लोकाध्यक्षाय नमः। ॐ लोकवन्द्याय नमः। ॐ लक्ष्मणाग्रपूजिताय नमः। ॐ वेदवेद्याय नमः। ॐ वज्रदेहाय नमः। ॐ वज्राङ्कुशधराय नमः। ॐ विश्ववन्द्याय नमः। ॐ विरूपाक्षाय नमः। ॐ विमलाङ्गविराजिताय नमः। ॐ विश्वस्थाय नमः। ॐ वायसारूढाय नमः। ॐ विशेषशुककारकाय नमः। ॐ विश्वरूपिणे नमः। ॐ विश्वगोप्त्रे नमः। ॐ विभावसुसुताय नमः। ॐ विप्रप्रियाय नमः। ॐ विप्ररूपाय नमः। ॐ विप्राराधनतत्पराय नमः। ॐ विशालनेत्राय नमः। ॐ विशिखाय नमः। ॐ विप्रदानुबहुप्रियाय नमः। ॐ विश्वसृष्टिसमुद्भूताय नमः। ॐ वैश्वानरसमद्युतये नमः। ॐ विष्णवे नमः। ॐ विरिञ्चये नमः। ॐ विश्वेशाय नमः। ॐ विश्वकर्त्रे नमः। ॐ विशाम्पतये नमः। ॐ वीराडाधारचक्रस्थाय नमः। ॐ विश्वभुजे नमः। ॐ विश्वभावनाय नमः। ॐ विश्वव्यापारहेतवे नमः। ॐ वक्रक्रूरविवर्जिताय नमः। ॐ विश्वोद्भवाय नमः। ॐ विश्वकर्मणे नमः। ॐ विश्वसृष्टिविनायकाय नमः। ॐ विश्वमूलनिवासिने नमः। ॐ विश्वचित्रविधायकाय नमः। ॐ विश्वाधारविलासिने नमः। ॐ व्यासेन कृतपूजिताय नमः। ॐ विभीषणेष्टवरदाय नमः। ॐ वाञ्छितार्थप्रदायकाय नमः। ॐ विभीषणसमाराध्याय नमः। ॐ विशेषसुखदायकाय नमः। ॐ विषमव्ययाष्टजन्मस्थोऽप्येकादशफलप्रदाय नमः। ॐ वासवात्मजसुप्रीताय नमः। ॐ वसुदाय नमः। ॐ वासवार्चिताय नमः। ॐ विश्वत्राणेकनिरतराय नमः। ॐ वाङ्गनोतीतविग्रहाय नमः। ॐ विराण्मन्दिरमूलस्थाय नमः। ॐ वलीमुखसुखप्रदाय नमः। ॐ विपाशाय नमः। ॐ विगतातङ्काय नमः। ॐ विकल्पपरिवर्जिताय नमः। ॐ वरिष्ठाय नमः। ॐ वरदाय नमः। ॐ वन्द्याय नमः। ॐ विचित्राङ्गाय नमः। ॐ विरोचनाय नमः। ॐ शुष्कोदराय नमः। ॐ शुक्लवपुषे नमः। ॐ शान्तरूपिणे नमः। ॐ शनैश्चराय नमः। ॐ शूलिने नमः। ॐ शरण्याय नमः। ॐ शान्ताय नमः। ॐ शिवायामप्रियङ्कराय नमः। ॐ शिवभक्तिमतां श्रेष्ठाय नमः। ॐ शूलपाणये नमः। ॐ शुचिप्रियाय नमः। ॐ श्रुतिस्मृतिपुराणज्ञाय नमः। ॐ श्रुतिजालप्रबोधकाय नमः। ॐ श्रुतिपारगसम्पूज्याय नमः। ॐ श्रुतिश्रवणलोलुपाय नमः। ॐ श्रुत्यन्तर्गतमर्मज्ञाय नमः। ॐ श्रुत्येष्टवरदायकाय नमः। ॐ श्रुतिरूपाय नमः। ॐ श्रुतिप्रीताय नमः। ॐ श्रुतीप्सितफलप्रदाय नमः। ॐ शुचिश्रुताय नमः। ॐ शान्तमूर्तये नमः। ॐ श्रुतिश्रवणकीर्तनाय नमः। ॐ शमीमूलनिवासिने नमः। ॐ शमीकृतफलप्रदाय नमः। ॐ शमीकृतमहाघोराय नमः। ॐ शरणागतवत्सलाय नमः। ॐ शमीतरुस्वरूपाय नमः। ॐ शिवमन्त्रज्ञमुक्तिदाय नमः। ॐ शिवागमेकनिलयाय नमः। ॐ शिवमन्त्रज्ञजपप्रियाय नमः। ॐ शमीपत्रप्रियाय नमः। ॐ शमीपर्णसमर्चिताय नमः। ॐ शतोपनिषदस्तुत्याय नमः। ॐ शान्त्यादिगुणभूषिताय नमः। ॐ शान्त्यादिषड्गुणोपेताय नमः। ॐ शङ्खवाद्यप्रियाय नमः। ॐ श्यामरक्तसितज्योतिषे नमः। ॐ शुद्धपञ्चाक्षरप्रियाय नमः। ॐ श्रीहालास्य क्षेत्रवासिने नमः। ॐ श्रीमते नमः। ॐ शक्तिधराय नमः। ॐ षोडशद्वयसम्पूर्णलक्षणाय नमः। ॐ षड्मुखप्रियाय नमः। ॐ षड्गुणेश्वर्यसंयुक्ताय नमः। ॐ षडाङ्गावरणोज्ज्वलाय नमः। ॐ षडक्षरस्वरूपाय नमः। ॐ षट्चक्रोपरिसंस्थिताय नमः। ॐ षोडशिने नमः। ॐ षोडशान्ताय नमः। ॐ षड्शक्तिव्यक्तमूर्तिमते नमः। ॐ षड्भावरहिताय नमः। ॐ षडङ्गश्रुतिपारगाय नमः। ॐ षट्कोणमध्यनिलयाय नमः। ॐ षट्शास्त्रस्मृतिपारगाय नमः। ॐ स्वर्णेन्द्रनीलमकुटाय नमः। ॐ सर्वाभीष्टप्रदायकाय नमः। ॐ सर्वात्मने नमः। ॐ सर्वदोषघ्नाय नमः। ॐ सर्वगर्वप्रभञ्जनाय नमः। ॐ समस्तलोकाभयदाय नमः। ॐ सर्वदोषाङ्गनाशकाय नमः। ॐ समस्तभक्तसुखदाय नमः। ॐ सर्वदोषनिवर्तकाय नमः। ॐ सर्वनाशक्षमाय नमः। ॐ सौम्याय नमः। ॐ सर्वक्लेशनिवारकाय नमः। ॐ सर्वात्मने नमः। ॐ सर्वदातुष्टाय नमः। ॐ सर्वपीडानिवारकाय नमः। ॐ सर्वरूपिणे नमः। ॐ सर्वकर्मणे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वकारकाय नमः। ॐ सुकृते नमः। ॐ सुलभाय नमः। ॐ सर्वाभीष्टफलप्रदाय नमः। ॐ सूर्यात्मजाय नमः। ॐ सदातुष्टाय नमः। ॐ सूर्यवंशप्रदीपनाय नमः। ॐ सप्तद्वीपाधिपाय नमः। ॐ सुरासुरभयङ्कराय नमः। ॐ सर्वसंक्षोभहारिणे नमः। ॐ सर्वलोकहितङ्कराय नमः। ॐ सर्वोदार्यस्वभावाय नमः। ॐ सन्तोषात् सकलेष्टदाय नमः। ॐ समस्तऋषिभिस्तुत्याय नमः। ॐ समस्तगणपावृताय नमः। ॐ समस्तगणसंसेव्याय नमः। ॐ सर्वारिष्टविनाशनाय नमः। ॐ सर्वसौख्यप्रदात्रे नमः। ॐ सर्वव्याकुलनाशनाय नमः। ॐ सर्वसंक्षोभहारिणे नमः। ॐ सर्वारिष्टफलप्रदाय नमः। ॐ सर्वव्याधिप्रशमनाय नमः। ॐ सर्वमृत्युनिवारकाय नमः। ॐ सर्वानुकूलकारिणे नमः। ॐ सौन्दर्यमृदुभाषिताय नमः। ॐ सौराष्ट्रदेशोद्भवाय नमः। ॐ स्वक्षेत्रेष्टवरप्रदाय नमः। ॐ सोमयाजिसमाराध्याय नमः। ॐ सीताभीष्टवरप्रदाय नमः। ॐ सुखासनोपविष्ठाय नमः। ॐ सद्यपीडानिवारकाय नमः। ॐ सौदामनीसन्निभाय नमः। ॐ सर्वालुल्यज्ञशासनाय नमः। ॐ सूर्यमण्डलसञ्चारिणे नमः। ॐ संहारास्त्रनियोजिताय नमः। ॐ सर्वलोकच्छेकराय नमः। ॐ सर्वारिष्टविधायकाय नमः। ॐ सर्वव्याकुलकारिणे नमः। ॐ सहस्रजपसुप्रियाय नमः। ॐ सुखासनोपविष्टाय नमः। ॐ संहारास्त्रप्रदर्शिताय नमः। ॐ सर्वालङ्कारसंयुक्तकृष्णगोदानुसुप्रियाय नमः। ॐ सुप्रसन्नाय नमः। ॐ सुरश्रेष्ठाय नमः। ॐ सुकोशाय नमः। ॐ सुखदाय नमः। ॐ सुहृदय नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धसङ्कल्पाय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वदाय नमः। ॐ सुखिने नमः। ॐ सुग्रीवाय नमः। ॐ सुधृतये नमः। ॐ साराय नमः। ॐ सुकुमाराय नमः। ॐ सुलोचनाय नमः। ॐ सुव्यक्ताय नमः। ॐ सच्चिदानन्दाय नमः। ॐ सुवीराय नमः। ॐ सुजनाश्रयाय नमः। ॐ हरिश्चन्द्रसमाराध्याय नमः। ॐ हेयोपादेयवर्जिताय नमः। ॐ हरिश्चन्द्रेष्टवरदाय नमः। ॐ हंसमन्त्रादिसंस्तुताय नमः। ॐ हंसवाहसमाराध्याय नमः। ॐ हंसवाहवरप्रदाय नमः। ॐ हृद्याय नमः। ॐ हृष्टाय नमः। ॐ हरिसखाय नमः। ॐ हंसाय नमः। ॐ हंसगतये नमः। ॐ हविषे नमः। ॐ हिरण्यवर्णाय नमः। ॐ हितकृते नमः। ॐ हर्षदाय नमः। ॐ हेमभूषणाय नमः। ॐ हविर्होत्रे नमः। ॐ हंसगतये नमः। ॐ हंसमन्त्रादिसंस्तुताय नमः। ॐ हनोमदर्चितपदाय नमः। ॐ हलधृतपूजिताय नमः। ॐ क्षेमदाय नमः। ॐ क्षेमकृते नमः। ॐ क्षेम्याय नमः। ॐ क्षेत्रज्ञाय नमः। ॐ क्षामवर्जिताय नमः। ॐ शूद्रघ्न्याय नमः। ॐ शान्तिदाय नमः। ॐ क्षेमाय नमः। ॐ क्षितिभूषाय नमः। ॐ क्षमाश्रयाय नमः। ॐ क्षमाधराय नमः। ॐ क्षयद्वाराय नमः। हरिः ओम्।